కొలువై ఉన్నాడు వీడే గోవిందరాజు నామయజ్ఞః సర్వగో హవై తత్ర విభుభవతి యత్రైతేన యజ్ఞేన యజన్తే ఏష వై ప్రభుర్నామయజ్ఞః सर्वगो हवै तत्र प्रभुभवति यत्रैतेन यज्ञेन यजन्ते एष वा ऊर्जस्वान्नामयज्ञः सर्वगो हवै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नामयज्ञः सर्वगो हवै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै विधृतो नामयज्ञः सर्वगो हवै तत्र विधृतं भवति यत्रैतेन यज्ञेन यजन्ते एष वै व्यावृत्तो नामयज्ञः सर्वगो हवै तत्र व्यावृत्तं भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रतिष्ठितो नामयज्ञः सर्वगो हवै तत्र प्रतिष्ठितं भवति यत्रैतेन यज्ञेन यजन्ते एष वै तेजस्वी नामयज्ञः सर्वगो हवै तत्र तेजस्वी भवति यत्रैतेन यज्ञेन यजन्ते एष वै ब्रह्मवर्चसी नामयज्ञः आहवै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्रैतेन यज्ञेन यजन्ते एष वा अदिव्याधिनामयज्ञः आहवै तत्र राजन्योतिव्याधि जायते यत्रैतेन यज्ञेन यजन्ते एष वै दीर्घो नामयज्ञः दीर्घायुषो हवै तत्र मनुष्या भवन्ति यत्रैतेन यज्ञेन यजन्ते एष वै
क्लुप्तो नाम यज्ञः कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते ओषधयः समोषधय ओषधयः संवदन्ते वदन्ते समोषधय ओषधयः संवदन्ते संवदन्ते वदन्ते सगं संवदन्ते सोमेन सोमेन वदन्ते सगो संवदन्ते सोमेन वदन्ते सोमेन सोमेन वदन्ते वदन्ते सोमेन सह सह सोमेन वदन्ते वदन्ते सोमेन सह सोमेन सह सह सोमेन सोमेन सह राज्ञा सह सोमेन सोमेन सह राज्ञा सह राज्ञा सह सह राज्ञा राज्ञेति राज्ञा यस्मै करोति करोति यस्मै यस्मै करोति ब्राह्मणो ब्राह्मणः करोति यस्मै यस्मै करोति ब्राह्मणः करोति ब्राह्मणो ब्राह्मणः करोति करोति ब्राह्मणस्तं तं ब्राह्मणः करोति करोति ब्राह्मणस्तं ब्राह्मणस्तं तं ब्राह्मणो ब्राह्मणस्तं राजन् राजन्तं ब्राह्मणो ब्राह्मणस्तगुं राजन् तगो राजन् राजन्तगो राजन् पारयामसि पारयामसि राजन्तगो राजन् पारयामसि राजन् पारयामसि पारयामसि राजन् राजन् पारयामसि पारयामसीति पारयामसि यो वैता ब्रह्मणो वेदा अमृतेनावृता पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजानदुः फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशीर्महामुने श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्
లాలనుచును చేరులల్ల నల్లిరుగడలా లాలనుచును చేరులల్ల నల్లిరుగడలా బాలగడవర గోపాల నిను చాల లాలనుచును చేరులల్ల నల్లిరుగడలా బాలగడవర గోపాల నిను చాల లాలి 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 ఉదుటు గుబ్బల సరములు ఇయాలలుగా పదరి కంకణ రవము బహుగతుల మృగా ఉదుటు గుబ్బల సరములు ఇయాలలుగా పదరి కంకణ రవము బహుగతుల మృగా ఒదిగి చెంపల కొప్పులొక్క్యూతవిగా ఒదిగి చెంపల కొప్పులొక్క్యూతవిగా ముదురు చెమటల నళికములు తొప్పు